ॐ घनानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणस्पद आनशृण्वन्नोतिभिः सीदसादनम् ॐ श्रीमहागणाधिपतये नमः। प्रणो देवी सरस्वती वाजयभिर्वाजनीवती धीनामभित्र्यवतु। श्रीमहासरस्वत्यै नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमाम् अनुमन्यत्तमास्ताय दुःखक्षयकरो भव। असाध्यसाधकस्वामिन् असाध्यन्तमकिं वद। रामदूतकृपां सिन्धो मत्कार्यं साध्य प्रभो। अध द्वितीयः सर्गः। ससागरमनादृश्यमतिक्रम्य महाबलः त्रिकूटशिखरे लङ्कां स्थितां स्वस्तो ददर्शः। ससागरमनादृश्यमतिक्रम्य महाबलः त्रिकूटशिखरे लङ्कां स्थितां स्वस्तो ददर्शः। तपःपादपमुक्तेन पुष्पवर्षेण वीर्यवान् अभिवृष्टस्त्यतस्तत्र बभौ पुष्पमयो यथा। योजनानां शतं श्रीमांस्तेर्द्वाप्युत्तमविक्रमः। अनिश्वसन् कपिस्तत्र नग्लानिमधिगच्छति। शतान्यहं योजनानां क्रमेयं सुबुहुन्यपि। किं पुनः सागरस्यान्तं सङ्ख्यातं शतयोजनम्। स तु वीर्यवतां श्रेष्ठप्लवतामपि चोत्तमः। जगामवेगवान् लङ्कां लङ्घयित्वा महोदधिं। स्याद्यलानि च नीलानि गन्धवन्ति वनानि च। गण्डवन्ति च मध्येन जगाम नगवन्ति च। शैलां चतुरुषं चन्नान् वनराजेश्च पुष्पिताहम्। अभिचक्राम तेजस्वी हनुमान् प्लवगर्षभः। स तस्मिन्नचले तिष्ठन् वनान्युपवनानि च। स नगाग्रे च तां लङ्कां ददर्श पवनात्मजः। सरलान् कर्णिकारां च खर्जूरांश्च सुपुष्पितान्। प्रियालान् मुचुलिन्दां च कुटजान् केतकानपि। प्रियङ्गून् गन्धपूर्णां च नीपान् सप्तच्छदांस्तथा। असनान् कोविदारां च करवीरां च पुष्पितान्। पुष्पभारनिबद्धां च तदा मुकुलितानपि। पादपान् विहगाकीर्णान् पवनादूतमस्तकान्। हंसकारण्डवाकीर्णा वापि पद्मोत्पलायुताः। आक्रीडान् विविधान् रम्यान् विविधांश जलाशयान्। सन्ततान् विविधैर्वृक्षैः सर्वतुफलपुष्पितैः। उद्यानानि च रम्यानि ददर्श कपिकुञ्जरः। समासाद्य च लक्ष्मीवान् लङ्कां रावणपालितां। हरिकाभिः सपद्माभिः सोत्पलाभिरलङ्कृतां। सीतापहरणार्थेन रावणेन सुरक्षितां। समन्दिता द्विचरद्भिश्च राक्षसैरुग्रदन्विभिः। काञ्चनेनावृतां रम्यां प्राकारेण महापुरीं। गृहैश्च ग्रहसङ्कासैः शारदाम्बुदसन्निभैः।
पाण्डराभिप्रतोलीविरुच्याभिरभिसंवृताम् अट्टालकशताकीर्णां पतकाध्वजमालिनीं तोरणैः काञ्चनैर्दिव्यैर्लतापङ्क्तिविचित्रितैः ददर्श हनुमान् लङ्कान् दिवि देवपुरीमिव गिरिमूर्ध्निस्थितां लङ्कां पाण्डुरैर्भवनैः शुभैः ददर्श स कपिश्रेष्ठः पुरमाकाशगं यदा पालितां राक्षसेन्द्रेण निर्मितां विश्वकर्मणा प्लवमानामिवाकाशे ददर्श हनुमान् पुरीं वप्रप्राकारजगनां विपुलां भुनवाम्बरां शतघ्निशूलकेशान्तामट्टालकवतंसकां मनसेव कृतां लङ्कां निर्मितां विश्वकर्मणा द्वारमुत्तरमासाद्य चिन्तयामास वानरः कैलासशिखरप्रज्ञामालिकन्तीमिवाम्बरम् दीयमानामिवाकाशमुच्छ्रितैर्भवनोत्तमैः सम्पूर्णां राक्षसैर्घोरैर्नागैर्भोगवतीमिव अचिन्त्यां सुकृतां स्पष्टां कुबेराद्युषितां पुराम् दंश्रुभिर्बहुभिः शूलैः शूलपट्टिसपाणिभिः रक्षितां राक्षसैर्घोरैर्गुहामासीविषैरिव तस्याश्च महतीं गुप्तिं सागरं च निरीक्ष्य सः रावणं च रिपुं घोरं चिन्तयामास वानरः आगत्यापेह हरयो भविष्यन्ति निरर्धकाः न हि युद्धेन वै लङ्का शक्या जेतुं सुरैरपीम् इमां तु विषयां दुर्गां लङ्कां रावणपालितां प्राप्यापि स महाबाहुः किं करिष्यति राघवः अवकाशो न सान्त्वस्य राक्षसेस्यभिगम्यते न दानस्य न भेदस्य नैव युध्यस्य दृश्यते चतुर्धामेव हि गतिर्वानराणां महात्मनां वालिपुत्रस्य नीलस्य मम राज्ञश्च धीमतः यावज्ञानामि वैदेहीं यदि जीवति वानवां यावज्ञानामि वैदेहीं यदि जीवति वानवां तत्रैव चिन्तयिष्यामि दृष्ट्वा तां जनकात्मजां ततः स चिन्तयामास मुहूर्तं कपिकुञ्जरः गिरिशृङ्गे स्थितस्तस्मिन् रामस्याभ्युदये रतः अनेन रूपेण यया न शक्या रक्षसां पुरीम् अनेन रूपेण मया न शक्या रक्षसां पुरीं प्रवेष्टुं राक्षसैर्गुप्ता क्रूरैर्बलसमन्वितैः उग्रौजसो महावीर्या बलवन्तश्च राक्षसाः वञ्चनीया मया सर्वे जानकीं परिमार्गताम् लक्ष्यालक्ष्येण रूपेण रात्रौ लङ्कापुरीमया प्रवेष्टुं प्राप्तकालं मे कृत्यं साधयितुं महत् तां पुरीं तादृशीं दृष्ट्वा दुरादर्शां सुरासुरैः हनुमां चिन्तयामास विनिश्चित्य मुहुर्मुहुः केनोपायेन पश्येयं मैथिलीं जनकात्मजाम् अदृष्टो राक्षसेन्द्रेण रावणेन दुरात्मनां न विनश्येत् कथं कार्यं रामस्य विदितात्मनः एकामेकश्च पश्येयं रहिते जनकात्मजां भूताश्चाद्धा विपद्यन्ते देशकालविरोधिताः विक्लवं दूतमासाद्य तमः सूर्योदये यथा
अद्दानद्दान्तरे बुद्धिर्निश्चितापि न शोभते घातयन्ति हि कार्याणि दूताः पण्डितमानिनः न विनश्येत् कथं कार्यं वैक्लव्यं न कथं भवेत् लङ्घनं च समुद्रस्य कथं नु न वृथा भवेत् मयि दृष्ट्वेतु रक्षोभिरामस्य विदितात्मनः भवेद्व्यर्थमिदं कार्यं रावणानर्धमिच्छतः न हि शक्यं क्वचित् सातु मविज्ञातेन राक्षसैः अपि राक्षसरूपेण किमुतान्येन केनचित् वायुरप्यत्तनाज्ञातश्चिरेदिति मतिर्मम न ह्यस्त्यविदितं किञ्चिद् राक्षसानां बलीयसाम् इहाहं यदि तिष्ठामि स्वेन रूपेण संवृतः विनाशमुपयास्यामि भर्तुरर्धश्च हीयते तदहं स्वेन रूपेण रजन्यां ह्रस्वतां गतः लङ्कामधिपदिष्यामि राघवस्यार्धसिद्धये रावणस्य पुरीं रात्रौ प्रविश्य सुदुरासदां विचिन्वन् भवनं सर्वं द्रक्ष्यामि जनकात्मजाम् इति सञ्चित्य हनुमान् सूर्यस्यास्तमयं कपिः आचकाङ्क्षे तदा वीरो वैदेह्यादर्शनोत्सुकः सूर्ये शास्तङ्गते रात्रौ देहं संक्षिप्य मारुतिः वृषदंशकमात्रः सन् बभूवाद्भुतदर्शनः प्रदोषकाले हनुमां स्तोर्णमुत्प्लुत्य वीर्यवान् प्रविवेश पुरीं रम्यां सुविभक्तमहापथां प्रासादमालाविततां स्तब्धैः काञ्चनराजतैः शतकुम्भमयैर्जालैर्गन्धर्वनगरोपमां सप्तभूमाष्टभूमैश्च सददस्य महापुरीं तलैस्फटिकसङ्कीर्णैः कार्तस्वरविभूषितैः वैडूर्यमणिचित्रैश्च मुक्ताजालविभूषितैः तलैः सुशिबिरेतानि भवनानि यत्र रक्षसां काञ्चनानि विचित्राणि तोरणानि च रक्षसां लङ्कामुद्योतयामासु सर्वतः समलङ्कृताम् अचिन्त्यामद्भुताकारां दृष्ट्वा लङ्कां महाकपिः आसीद्विषण्णो हृष्टश्च वैदेह्या दर्शनोत्सुकः स पाण्डुरोद्व्यद्दविमानमालिनीं महार्हजाम्बूनदजालतोरणां यशस्विनीं रावणबाहुपालितां क्षपाचरैर्भीमबलैः समावृताम् चन्द्रोऽपि सा शिव्यमिवास्य कुर्वं स्तारागणैर्मध्यगतो विराजन् ज्योत्स्नावितानेन वित्यत्य लोकमुत्तिष्ठतेनैकसहस्ररश्मिः शङ्खप्रभं क्षीरमृणालवर्णमुद्गच्छमानं व्यवभासमानं ददर्श चन्द्रं स हरिप्रवीरपोप्लूयमानं सरसीवहंसं सुखप्रभं क्षीरमृणालवर्णमुद्गच्छमानं व्यवभासमानं ददर्श चन्द्रं स हरिप्रवीरपोप्लूयमानं सरसीवहंसम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे द्वितीयः सर्गः समाप्तः। आपदमभर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमाम् अनुमन्यत्तमास्ताय दुःखक्षयकरो भव। अध तृतीयः सर्गः। सलम्बशिखरे लम्बे लम्बतो यदसन्निभे
सत्त्वमास्ताय मेधावी हनुमान् मारुतात्मजः सलम्बशिखरे लम्बे लम्बतो यदसन्निभे सत्त्वमास्ताय मेधावी हनुमान् मारुतात्मजः निशिलङ्कां महासत्त्वो विवेश कपिकुञ्जरः रम्यकाननतो याढ्यां पुरीं रावणपालितां शारदाम्बुदरप्रक्यैर्भवनैरुपशोभितां सागरोपमुनिर्घोषां सागरानिलसेवितां सुपुष्टबलसङ्गुष्टां यथैव विटपावतीं चारुतोरणनिर्यूहां पाण्डुरद्वारतोरणां भुजगाचरितां गुप्तां शुभां भोगवतीमिव तां सविद्युद्घनाकीर्णां ज्योतिर्मार्गनिवेशितां मन्दमारुतसञ्चारां यथेन्द्रस्यामरावतीं शातकुम्भेन महता प्राकारेणाभिसंवृतां किङ्किणीजालघोषाभिपताकविरलङ्कृताम् आसाद्य सहसा वृष्टप्राकारमधिपे दिवान् विस्मयाविष्टहृदयः पुरीमालोक्य सर्वतः जाम्बूनदमयैर्द्वारैर्वैडूर्यकृतवेदिकैः वज्रस्फटिकमुक्ताभिर्मणिकुट्टिमभूषितैः तप्तहाटकनिर्यूहैराजतामलपाण्डुरैः वैडूर्यकृतसोपानैः स्फाटिकान्तरपांशुभिः चारुसञ्जवनोपेतैः कमिवोत्पतितैः शुभैः क्रौञ्चबर्हिणसङ्गुष्ठैर्राजहंसनिवेशितैः तूर्याभरणनिर्घोषैः सर्वतः प्रतिनादिताम् वस्वोकसारा प्रतिमां तां वीक्ष्य नगरीं ततः कमिवोत्पतितां लङ्कां जहर्ष हनुमान् कपिः तां समेक्ष पुरीं रम्यां राक्षसाधिपतेः शुभाम् अनुत्तमामृद्धियुतां चिन्तयामास वीर्यवान् नेयमन्येन नगरी शक्या दर्शयितुं बलात् रक्षिणा रावणबलैरुद्यतायुधधारिभिः कुमुदाङ्गदयोर्वापि शुशेनस्य महाकपेः प्रसिद्धेयं भवेद्भूमिर्मयिन्दद्विविधयोरपि विवस्वतस्तनूजस्य हरेश्च कुशपर्वणः वृक्षस्य केतुमालस्य मम चैव गतिर्भवेत् समीक्ष्य तु महाबाहुराघवस्य पराक्रमं लक्ष्मणस्य च विक्रान्तमभवत्प्रीतिमान् कपिः तां रत्नवसनोपेतां गोष्ठागारावतंसकां यन्त्रागारस्तनीवृद्धां प्रमदामिव भूषितां तान्नष्टतिमिरां दीपैर्भास्वरैश्च महागृहैः नगरीं राक्षसेन्द्रस्य ददर्श स महाकपिः अदसा हरिशार्दूलं प्रविशन्तं महाबलं नगरीस्वेन रूपेण ददर्श पवनात्मजं सा तं हरिवरं दृष्ट्वा लङ्का रावणपालितां स्वयमेवोत्थिता तत्र विकृता ननदर्शनां पुरस्तात् कपिवर्यस्य वायुसूनोरतिष्ठतां मुञ्चमाना महानादमब्रवीत् पवनात्मजं कस्त्वं केन च कार्येण इह प्राप्तो वनालयां कदयस्येह यत्तत्त्वं यावत् प्राणाधरन्ति ते न शक्यं कल्वियं लङ्का प्रवेष्टुं वानरत्वयां रक्षिता रावणबलैरभिगुप्ता समन्ततः अदतामब्रवीद्वीरो हनुमानग्रतस्थितां कथयिष्यामि ते तत्त्वं यन्मां त्वं परिपृच्छसि का त्वं विरूपनयना पुरद्वारेव तिष्ठसि किमद्दं चापि मां रुद्ध्वा निर्भर्तृ यदि
निर्भत्सयसि दारुणाम् हनुमद्वचनं श्रुत्वा लङ्का सा कामरूपिणी उवाच वचनं क्रुद्धा परुषं पवनात्मजम् अहं राक्षसराजस्य रावणस्य महात्मनः आज्ञाप्रतीक्षा दुर्दर्शा रक्षामि नगरीमिमां न शक्या मामवज्ञाय प्रवेष्टुं नगरी त्वया अद्य प्राणैः परित्यक्तस्वप्यसे निहतो मया अहं हि नगरी लङ्का स्वयमेव प्लवङ्गमां सर्वतः परिरक्षामि हेतत्ते कथितं मया लङ्काया वचनं श्रुत्वा हनुमान् मारुतात्मजः यत्नवान् स हरिश्रेष्ठस्थितः शैल इवापरः ततां श्रीरूपविकृतां दृष्ट्वा वानरपुङ्गवः आबभाषेदमेधावी सत्त्ववान् प्लवगर्षभः द्रक्ष्यामि नगरीं लङ्कां साट्टप्राकारतोरणाम् इत्यर्धमिव सम्प्राप्तः परं कौतूहलं हि मे वनान्युपवनानीह लङ्कायाः काननानि च सर्वतो गृहमुख्यानि द्रष्टुमागमनं हि मे तस्य तद्वचनं श्रुत्वा लङ्का सा कामरूपिणी भूय एव पुनर्वाक्यं बभाषे पुरुषाक्षरम् मामनिर्जित्य दुर्बुद्धे राक्षसेश्वरपालितां न शक्यमद्य ते द्रष्टुं पुरीयं वनराधमां ततः स कपिशार्दूलतामुवाच निशाचरीं दृष्ट्वा पुरीमिमां भद्रे पुनर्यास्ये यदा गतं पुनर्यास्ये यथा गतं ततः कृत्वा महानादं सा वै लङ्का भयावहं तलेन वानरश्रेष्ठं ताडयामास वेगिताम् ततः स कपिशार्दूलो लङ्कया ताडितो वृशं ननाद सुमहानादं वीर्यवान् पवनात्मजः ततः संवर्तयामास वामहस्तस्य सोऽङ्गुलीः मुष्टिनाभिजगानैनां हनुमान् क्रोधमूर्छितः स्त्रीचेति मन्यमानेन नातिक्रोधः स्वयं कृतः सा तु तेन प्रहारेण विह्वलाङ्गी निशाचरीं पपात सहसा भूमौ विकृताननदर्शनां ततस्तु हनुमान् प्राज्ञस्तां दृष्ट्वा विनिपातितां कृपाञ्चकार तेजस्वी मन्यमानस्त्रियन्तु तां ततो वै वृषसंविघ्ना लङ्का सा गद्गदाक्षरम् उवाच गर्वितं वाक्यं हनुमन्तं प्लवङ्गमं प्रसीद सुमहाबाहु त्रायस्व हरिसत्तमां समये सौम्य तिष्ठन्ति सत्त्ववन्तो महाबलाः अहं तु नगरी लङ्का स्वयमेव प्लवङ्गमां निर्जिताहं त्वया वीरविक्रमेण महाबलः इदं तु तद्यं शृणु वै ब्रुवन्त्या मे हरीश्वर स्वयंभुवा पुरा दत्तं वरदानं यथा मम यदा त्वां वानरः कश्चिद्विक्रमाद्वशमानयेतु तदा त्वया हि विज्ञेयं रक्षसां भयमागतम् स हि मे समयः सौम्य प्राप्तोऽद्य तव दर्शनात् स्वयंभू विहितः सत्त्वो न तस्यास्त्यव्यतिक्रमः सीतानिमित्तं राज्ञस्तु रावणस्य दुरात्मनः रक्षसां चैव सर्वेषां विनाशः समुपागतः तत्प्रविश्य हरिश्रेष्ठपुरीं रावणपालिताम् विदस्व सर्वकार्याणि यानीह वाञ्छसि प्रविश्य शापोपहतां हरीश्वरशुभां पुरीं राक्षसमुख्यपालितां यदृच्छया त्वं जनकात्मजां सतीं विमार्ग सर्वत्र गतो यदा सुखं
प्रविश्य चापोपहतां हरीश्वरशुभां पुरीं राक्षसमुख्यपालितां यदृच्छया त्वं जनकात्मजां सतीं विमार्ग सर्वत्र गतो यथा सुखम्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे तृतीयः सर्गः समाप्तः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमां हनुमन्यत्नमास्थाय दुःखक्षयकरो भवाम्। अथ चतुर्दशसर्गः। स निर्जित्य पुरीं श्रेष्ठां लङ्कां तां कामरूपिणीं विक्रमेण महातेजा हनुमान् कपिसत्तमः। स निर्जित्य पुरीं श्रेष्ठां लङ्कां तां कामरूपिणीं विक्रमेण महातेजा हनुमान् कपिसत्तमः। अद्वारेण महाबाहुप्राकारमविपुप्लुवे निशिलङ्कां महासत्त्वो विवेश कपिकुञ्जरः। प्रविश्य नगरीं लङ्कां कपिराजहितङ्करः चक्रेदपादं सव्यं च शत्रूणां सतु मूर्धनीं प्रविष्टः सत्त्वसम्पन्नो निशायां मारुतात्मजः समहापदमास्ताय मुक्ता पुष्पविराजितम्। ततस्तु तां पुरीं लङ्कां रम्यामभिययौ कपिः अशितोत्कृष्टनिनदैस्तूर्यघोषपुरःसरैः वज्राङ्कुशनिकासैश्च वज्रजालविभूषितैः गृहमुख्यै पुरी रम्या भवासेद्यौरिवाम्बुदैः प्रज्ज्वाल तदा लङ्का रक्षोगणगृहैः शुभैः सिताभ्रसदृशैः चित्रैः पद्मस्वस्तिकसंस्थितैः वर्धमानगृहैश्चापि सर्वतः सुविभूषिता ताञ्चित्रमाल्याभरणां कपिराजहितङ्करः राघवार्धं चरन् श्रीमान् ददर्श च ननन्द च भवनाद्भवनं गच्छन् ददर्श पवनात्मजः विविधाकृतिरूपाणि भवनानि ततस्ततः शुश्रावमधुरं गीतातृस्थानस्वरभूषितम् स्त्रीणां मदसमृद्धानां दिवि चाप्सरसामिव शुश्रावकाञ्चीनिनदं शुश्रावकाञ्चीनिनदं नूपुराणां च निस्वनं सोपानन्नदांश्चैव भवनेषु महात्मनाम् आस्फोटितनिनादां चक्ष्वेलितां च ततस्ततः शुश्रावजपतां तत्र मन्त्रान् रक्षो गृहेषु वै स्वाध्यायनिरतां चैव यातु धानान् ददर्शसः रावणस्तव संयुक्तान् गर्जतो राक्षसानपि राजमार्गं समावृत्य स्थितं रक्षो बलं महतु ददर्श मध्यमे गुल्मे रावणस्य चरान् बहून् दीक्षितान् जटिलान् मुण्डान् गोजिनाम्बरवाससः दर्भमुष्टिप्रहरणानग्निकुण्डायुधास्तदा कूटमुद्गरपाणिं स दण्डायुधधरानपि एकाक्षानेककर्णां स लम्बोदरपयोधरान् करालान् भुग्नवक्त्रां स विकटान् वामनांस्तथा दन्विनः खड्गिनश्चैव शतघ्नीमुसलायुधान् परिगोत्तमहस्तां स विचित्रकवचोज्ज्वलान् नातिस्थूलान्नातिकृशान्नातिदीर्घातिह्रस्वकान् नातिगौरान्नातिकृष्टान्नातिमहाबलान्
दृष्टान्नातिकुब्जान्न वामनान् विपुरान् बहुरूपांश सुरूपांश सुवक्षसः ध्वजीन् पताकिनश्चैव ददर्श विविधायुधान् शक्तिवृक्षायुधांश्चैव पट्टिशासनिधारिणः क्षेपणीपाशहस्तांश ददर्श स महाकपिः सग्विनस्त्वनुदीप्तांश वराभरणभूषितान् नानावेशसमायुक्तान् यदा स्वैरगतान् बहून् तीक्ष्णशूलधरांश्चैव वज्रिनश्च महाबलान् शतसाहस्रमव्यग्रमारक्षं मध्यमं कपिः रक्षोऽधिपतिनिर्दिष्टं ददर्शान्तः पुराग्रतः स तदा तद्गृहं दृष्ट्वा महाहाटकतोरणं राक्षसेन्द्रस्य विख्यातमद्रिमूर्ध्नि प्रतिष्ठितं पुण्डरीकावतंसाभिः परिकाभिः समावृतं प्राकारावृतमध्यन्तं ददर्श स महाकपिः त्रिविष्टपनिभं दिव्यं दिव्यनादविनादितं वाजिहेषितसंगुष्टं नादितं भूषणैस्तदा रथैर्यानैर्विमानैश्च तदा हयगजैः शुभैः वारणैश्च चतुर्दन्तैः श्वेताभ्रनिचयोपमैः भूषितं रुचिरद्वारं मत्तैश्च मृगपक्षिभिः रक्षितं सुमहावीर्यैर्यातु दानैः सहस्रशः राक्षसाधिपतेर्गुप्तमाविवेश महाकपिः स हेमजाम्बूनदचक्रवालं महार्हमुक्तामणिभूषितान्तं पर्यार्धकाला गुरुचन्दनाक्तं स रावणान्तःपुरमाविवेश स हेमजाम्बूनदचक्रवालं महार्हमुक्तामणिभूषितान्तं पर्यार्धकाला गुरुचन्दनाक्तं स रावणान्तःपुरमाविवेश। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे चतुर्दश सर्गः समाप्तः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमाम् अनुमन्यत्तमास्ताय दुःखक्षयकरो भव। अथ पञ्चमः सर्गः। ततः समद्यं गतुमं सुमन्तं ज्योत्स्नावितानं महदद्रुमन्तं। ततः समद्यं गतमं सुमन्तं ज्योत्स्नावितानं महदुद्वमन्तं। ददर्श धीमान् दिवभानुमन्तं गोष्ठे वृषं मत्तमिव भ्रमन्तं। ततः समद्यं गतमं सुमन्तं ज्योत्स्नावितानं महदुद्वमन्तं। ददर्श धीमान् दिविभानुमन्तं गोष्ठे वृषं मत्तमिव भ्रमन्तं। लोकस्य पापानि विनाशयन्तं महोदधिं चापि समेदयन्तं। भूतानि सर्वाणि विराजयन्तं ददर्श सीतां सुमदाभियान्तं। या भाति लक्ष्मीर्भुवि मन्दरस्ता तदा प्रदोषेषु च सागरस्ता। तदैव तोयेषु च पुष्करस्ता रराजसा चारुनिशाकरस्ता। हंसो यदा राजतपञ्जरस्तः सिंहो यदा मन्दरकन्दरस्तः। वीरो यदा गर्वितकुञ्जरस्तस्यन्द्रोऽपि बभ्राज तदाम्बरस्तः। यतः ककुद्मानिव तीक्ष्णशृङ्गो महाचलश्वेत इवोच्चशृङ्गः। अस्तीव जाम्बूनदबद्धशृङ्गो रराजचन्द्रपरिपूर्णशृङ्गः। विनष्टसीताम्बुतुषारपङ्को महाग्रहग्राह विनष्टपङ्कः।
प्रकाशलक्ष्म्याश्रय निर्मलाङ्को रराजचन्द्रो भगवान् शशाङ्कः शिलातलं प्राप्य यदा मृगेन्द्रो महारणं प्राप्य यदा गजेन्द्रः राज्यं समासाद्य यदा नरेन्द्रस्तदा प्रकाशो विरराजचन्द्रः प्रकाशचन्द्रोदयनष्टदोषप्रवृद्धरक्षपिशिताशदोषः प्रकाशचन्द्रोदयनष्टदोषप्रवृद्धरक्षपिशिताशदोषः रामाभिरामेरितचित्तदोषस्वर्गप्रकाशो भगवान् प्रदोषः तन्त्रीष्वणाकर्णसुखा प्रवृत्ता स्वपन्ति नार्यपतिभिः सुवृत्ताः नक्तञ्चराश्चापि तदा प्रवृत्ता विहर्तुमद्यद्भुतरौद्रवृत्ताः मत्तप्रमत्तानि समाकुलानि रदास्वभद्रासनसङ्कुलानि वीरश्रिया चापि समाकुलानि ददर्श धीमान् सकपिकुलानि वीरश्रिया चापि समाकुलानि ददर्श धीमान् सकपिकुलानि परस्परं चाधिकमाक्षिपन्ति भुजां च पीना नदी निक्षिपन्ति मत्तप्रलापा नदिकं क्षिपन्ति मत्तानि चान्योनमधिक्षिपन्ति रक्षांसि वक्षांसि च विक्षिपन्ति गात्राणि कान्तासु च विक्षिपन्ति रूपाणि चित्राणि च विक्षिपन्ति दृढानि चापानि च विक्षिपन्ति ददर्शकान्ताश्च समालभन्त्यस्तदा परास्तत्र पुनः स्वपन्त्यः सुरूपवक्त्राश्च तदा हसन्त्यः क्रुद्धा परश्चापि सुरूपवक्त्राश्च तदा असन्त्यः क्रुद्धा पराश्चापि विनश्वसन्त्यः महागजैश्चापि तदा नदद्भिः सुपीजितैश्चापि तदा सुदद्भिः रराजवीरैश्च विनिश्वसद्भिः ह्रदो भुजङ्गैरिव निःश्वसद्भिः बुद्धिप्रदानान् रुचिराभिधानान् संश्रद्धदानां जगतप्रदानान् नानाविधानान् रुचिराभिधानान् ददर्श तस्यां पुर्यातुदानान् ननन्द दृष्ट्वा स च तान् स्वरूपान् नानागुणानात्मगुणानुरूपान् विद्योदमानान् स तदानुरूपान् ददर्श काञ्चिच्च पुनर्विरूपान् ततो वरार्हासु विशुद्धभावास्तेषां स्त्रियस्तत्र महानुभावाः प्रियेषु पानेषु च सक्तभावा ददर्श तारा इव सुप्रभावाः श्रिया ज्वलन्ति स्त्रपयोपरूढाः श्रिया ज्वलन्ति स्त्रपयोपगूढा निशीदकाले रमणोपगूढाः ददर्श काश्चित् प्रमदोपगूढा यदा विहङ्गा कुसुमोपगूढाः अन्या पुनर्हर्म्यतलोपविष्टास्तत्र प्रियाङ्केषु सुखोपविष्टाः भर्तुप्रिया धर्मपरानिविष्टा ददर्श धीमान् मदनाविष्टाः अप्रावृता काञ्चन राजिवर्णा काञ्चित् पराध्यास्तपनीयवर्णाः पुनश्च काञ्चित् शशलक्ष्मवर्णा कान्तप्रहीना रुचिराङ्गवर्णाः ततः प्रियान् प्राप्य मनोभिरामान् सुप्रीतयुक्ता प्रसमीक्ष्य रामाः गृहेषु हृष्टा परमाभिरामा हरिप्रवीरः स ददर्श रामाः चन्द्रप्रकाशाश्चिः वक्त्रमाला वक्त्राश्च पक्ष्माश्च सुनेत्रमालाः विभूषणानां च ददर्शमाला शतह्रदानामिव चारुमालाः नत्वेव सीतां परमाभिजातां प्रतिष्ठिते राजकुले प्रजातां लतां प्रफुल्लामिव साधुजातां ददर्श तन्वी मनसाभिजातां
सनातने वर्त्मनि सन्निविष्टां रामेक्षणां तां मदनाविविष्टां भर्तुर्मनः श्रीमदनुप्रविष्टां स्त्रीभ्यो वराभ्यश्च सदा विशिष्टां न त्वेव सीतां परमाभिजातां परिस्थितेजा राजकुले प्रजातां लतां प्रफुल्लामिव साधुजातां ददर्श तन्वीं मनसाभिजातां सनातने वर्त्मनि सन्निविष्टां रामेक्षणां तां मदनाभिविष्टां भर्तृर्मनः श्रीमदनुप्रविष्टां स्त्रीभ्यो वराभ्यश्च सदा विशिष्टाम् उष्णार्दितां सानुसृतास्रकण्ठीं पुरावरार्होत्तमनिष्ककण्ठीं सुजातपक्ष्मामभिरक्तकण्ठीं वने प्रनुत्तामिव नीलकण्ठीम् अव्यक्तरेकामिव चन्द्ररेखां पां सुप्रदिग्धामिह हेमरेखां क्षतप्ररूढामिव वानरेकां वायुप्रभिन्नामिव मेघरेखां सीतामपश्यन्मनुजेश्वरस्य रामस्य पत्नीं वदतां वरस्य बभूव दुःखाभिहतश्चिरस्य प्लवङ्गमो मन्द इवाचिरस्य सीतामपश्यन्मनुजेश्वरस्य रामस्य पत्नीं वदतां वरस्य बभूव दुःखाभिहतश्चिरस्य प्लवङ्गमो मन्द इवाचिरस्य। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे पञ्चमः सर्गः समाप्तः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमाम् हनुमन्यत्नमास्ताय दुःखक्षयकरो भव।